अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ अंजना प्राणलिंग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्। ॐ
अञ्जना प्राणलिङ्ग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक् ॐ अञ्जना प्राणलिङ्ग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक् ॐ अञ्जना प्राणलिङ्ग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक् ॐ अञ्जना प्राणलिङ्ग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक् ॐ अञ्जना प्राणलिङ्ग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक् ॐ अञ्जना प्राणलिङ्ग च वायुवंशो भवः श्रुतिः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक्